कैवल्योपनिषत् शांति मंत्रम। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांस्तनूभिः व्यसेम देवहितं यदायुः स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। प्रथमखंडम मंत्रम ఒకటో మంత్రం। अधास्वलायनो भगवन्तं परमेष्टि समुपसमेत्योवाच अधीहि भगवन् ब्रह्म विद्यां वरिष्ठां सदा सद्भिः सेव्यमानां निगूढां यया चिरात् सर्वपापं व्यपोह्य परात् परं पुरुषं याति विद्वान्। तस्मै सहोवाच पितामहश्च श्रद्धा भक्ति ध्यानयोगादवैः न कर्मणा न प्रजया धनेन त्यागेनैकेन अमृतत्वमानसुः परेण नाकं निहितं गुहायां विभ्राजते यद्य तयो विसन्ति वेदान्तविज्ञान सुनिश्चितार्थः संन्यासयोगा द्वैः शुद्धसत्त्वाः ते ब्रह्मलोकेषु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे विविक्तदेशे च सुखानसस्ता शुचिः समग्रीव शिरः शरीरः अत्याश्रमस्थः सकलेन्द्रियाणि निरुध्य भक्ता स्वगुरुं प्रणम्य हृत्पुण्डरीकं विरजं विशुद्धा विचिन्त्य मध्ये विशदं विशोकम् अचिन्त्यमव्यक्तमनन्तरूपं शिवं प्रशान्तममृतं ब्रह्मयोनिं तथादिमध्यान्तविहीनमेकं विभुं चिदानन्दमरूपमद्भुतम् उमासहायं परमेश्वरं प्रभुं त्रिलोचनं नीलकण्ठं प्रशान्तं ध्यात्वा मुनिर्गच्छति भूतयोनिं समस्तसाक्षिं तमसः परस्तात्।